बच्चों, आज हम कक्षा 8 संस्कृत 8 ग्रेड का अध्याय 2 कालाग्यो वराहमिहिरः के प्रश्नोत्तर लिखेंगे। निर्देश बहुविकल्पीय प्रश्नः। प्रश्न 1 मंत्र द्रष्टारः ऋषयः। प्रश्न 2 कालगणना कस्मिन् शास्त्रे। इसका उत्तर है अ ज्योतिष शास्त्रे। प्रश्न 3 वराहमिहिरः केन ज्योतिष विद्याम् अध्यगच्छत्। तो इसका सही उत्तर है स स्वकीय पित्रा। प्रश्न 4 वैदेज्ञः वैज्ञानिकः च कः आसीत्। तो इसका सही उत्तर है अ वराहमिहिरः। प्रश्न 5 बालको जायत पदे कः संधि अस्ति। तो इसका सही आंसर है ब विसर्ग संधि। निर्देश रिक्त स्थानानि पूरयत्। प्रश्न 6 वराहमिहिरस्य जन्म 499 ख्रीस्ताब्दे अभवत्। प्रश्न 7 उज्जयिनी विद्यायाः प्रमुख केन्द्रम् आसीत्। प्रश्न 8 आदित्य दासस्य पुत्रः वराहमिहिरः आसीत्। प्रश्न 9 चन्द्रः सूर्यस्य प्रकाशेन प्रकाशयेत्। प्रश्न 10 आसीत् पदे लङ् लकारः अस्ति। निर्देशः एक पदेन उत्तरं लिखत्। वराहमिहिरः कुत्र गत्वा खगोलशास्त्रं पठितवान्। तो पाटलिपुत्र नगरम्। प्रश्न 12 कपित्थ ग्रामः कुत्र अस्ति। तो उज्जयिन्याः निकटे। प्रश्न 13 पादपाः वाल्मीकाश्च अधो भौमिक जल स्थितं प्रदर्शयन्ति इति कस्य कथनम् आसीत्। तो वराहमिहिरस्य। प्रश्न 14 भारते वराहमिहिरः कस्य प्रथमः आचार्यः अस्ति। तो फलित ज्योतिषस्य। निर्देशः एक वाक्येन उत्तरं लिखत्। प्रश्न 15 वराहमिहिरेण विरचितः ग्रन्थेषु कस्याः गुणतत्त्वानां प्रतिपादनमस्ति। तो वराहमिहिरेण विरचितः ग्रन्थेषु खगोलविद्यायाः गुणतत्त्वानां प्रतिपादनमस्ति। प्रश्न 16 वराहमिहिरः कस्या स्थाने वैज्ञानिक दृष्टिकोणस्य महत्त्वं प्रतिपादितवान्। सः गतानुगतिकायाः स्थाने वैज्ञानिक दृष्टिकोणस्य महत्त्वं प्रतिपादितवान्। प्रश्न 17 आदित्य दासः कस्य उपासकः आसीत्। तो आदित्य दासः आदित्योपासकः आसीत्। प्रश्न 18 कस्य संरक्षणे बहुविध कला विज्ञान सांस्कृतिक केन्द्रादीनि संरक्षितानि आसन्। तो उज्जयिन्याः गुप्तवंशस्य संरक्षणे बहुविध कला विज्ञान सांस्कृतिक केन्द्रादीनि संरक्षितानि आसन्। निर्देशः दीर्घ उत्तरं लिखत्। प्रश्न 19 वराहमिहिरस्य ज्योतिषशास्त्रे योगदानं लिखत्। तो वराहमिहिरस्य कृता कालगणना प्रामाणिकी अस्ति। सः सर्वप्रथम प्रतिपादितवान् यत् चन्द्रस्य प्रकाशः स्वकीयः नास्ति, अपितु सः सूर्यस्य प्रकाशेन प्रकाश्यते। वराहमिहिरः पृथ्व्याः गोलकत्वं गुरुत्वाकर्षणस्य सिद्धान्तः पर्यावरणविज्ञानं जलविज्ञानं भूविज्ञानमपि विस्तरेण विवेचितम्। प्रश्न 20 कालाग्यो वराहमिहिरः इत्यस्मिन् पाठे समागतान् षष्ठीविभक्तियुक्तान् पदान् चित्वा लिखत्। यथा सूर्यस्य वराहमिहिरस्य गुप्तवंशस्य वैज्ञानिक दृष्टिकोणस्य फलित ज्योतिषस्य चन्द्रस्य गुरुत्वाकर्षणस्य विद्वांजनानां गुणतत्त्वानां खगोलतत्त्वानां विद्यायाः गतानुगतिकायाः
पृथ्व्याः। इसी के साथ हमारा द्वितीय पाठ यहीं समाप्त होता है। जल्दी ही हम तृतीय पाठ के साथ पुनः मिलेंगे।